करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। गतदिनादारभ्य अस्माभिः प्रातिपदिकार्थलिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे परिमाणग्रहणस्य दीक्षित मतेन किं फलम् इति वयं सर्वेपि इदानीं पठामः। गतदिने अस्माभिः तस्य फलं प्रोक्तं। द्रोणो बृहरिति वाक्यजन्यः यः शाब्दबोधः तस्मिन् शाब्दबोधे संसर्ग विधया परिच्छेद्य परिच्छेदक भाव संबंधस्य भानमेव परिमाणग्रहणस्य फलं, न तु प्रथमोत्पत्तिः। द्रोण प्रातिपदिकात् प्रथमा विभक्तिस्तु प्रातिपदिकार्थमात्रे प्रथमा इत्यंशेन द्रोण शब्दस्य अनियतलिंगकत्वे लिंगमात्रे प्रथमा इत्यंशेन वा तत्र प्रथमा भवितुम् अर्हति। किन्तु यदि अत्र प्रातिपदिकार्थे प्रथमा क्रियते तदा द्रोणो बृहरिति वाक्यजन्य शाब्दबोधे संसर्ग विधया अभेदस्य भानं स्यात्। यतो हि व्युत्पत्तिः वर्तते नामार्थयोर अभेद संसर्ग एव। अतः अनया व्युत्पत्त्या द्रोण ब्रीहि पदार्थयोः अभेद भानं स्यात्। तस्य भानस्य समीहा अत्र नास्ति। अत्र इष्टः शाब्दबोधः वर्तते द्रोण रूपं यत् परिमाणं तत्परिच्छिन्नो ब्रीहि। अयम् इष्टः शाब्दबोधः न जायते, अपितु प्रातिपदिकार्थे प्रथमायां कृतायां द्रोणापदिकार्थस्य ब्रीहि प्रातिपदिकार्थे अभेदान्वये द्रोणाभिन्नो ब्रीहि इति अनिष्टः शाब्दबोधः प्रसज्येत। अतः अनिष्ट शाब्दबोध वारणाय इष्ट शाब्दबोध संपादनाय च अत्र सूत्रे भगवता परिमाणग्रहणं कृतम् इति दीक्षितस्य अभिप्रायः। एवञ्च द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो ब्रीहि इति इष्टः शाब्दबोधः गतदिने अस्माभिः उक्तमासीत्। तदनन्तरं पूर्वपक्षिणा आशंका कृता, भो द्रोण प्रातिपदिकात् प्रातिपदिकार्थेव प्रथमास्तु, तथापि द्रोण पदार्थस्य ब्रीहि पदार्थे परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वये कृते सति द्रोण परिच्छिन्नः ब्रीहि इति शाब्दबोधः भवितुमर्हति। तदा एका व्युत्पत्तिः उक्ता, नामार्थयोर अभेदेव संसर्गः। इयं व्युत्पत्तिः बाधिका अस्ति। अस्यां व्युत्पत्तौ सत्याम् एकस्य नामार्थस्य द्वितीये नामार्थे अभेदेव संसर्गः भवति, न तु परिच्छेद्य परिच्छेदक भाव संसर्गः इति सिद्धान्तिना उत्तरितम्। तदुपरि पुनः पूर्वपक्षी आक्षिपति, अयि भो, यदि क्वचित् नामार्थयोः भेद संबंधः दृष्टः तर्हि अत्रापि नामार्थयोः भेद संसर्गः कर्तुं शक्यते। तदा कुत्र दृष्टम् इति प्रश्नः समायाति। अस्मिन् प्रश्ने जाते पूर्वपक्षी आह अषष्ठ्यर्थ बहुव्रीहौ। या खलु व्युत्पत्तिः नामार्थयोर अभेद संसर्गेव, इयं व्युत्पत्तिः अषष्ठ्यर्थ बहुव्रीहौ व्यभिचरिता। तत्र अस्याः व्युत्पत्तेः व्यभिचारः अस्ति। कुतः? तत्र द्वयोः नामार्थयोः भेदेव संसर्गः अभेद संसर्गः न दृश्यते। तदा अस्माभिः विवरणमपि कृतं। बहुव्रीहि द्वितीयार्थादारभ्य सप्तम्यर्थपर्यन्तं भवति। अर्थात् प्रथमार्थं विहाय द्वितीयार्थे तृतीयार्थे चतुर्थ्यर्थे पंचम्यर्थे षष्ठ्यर्थे सप्तम्यर्थे एषु अर्थेषु बहुव्रीहि समासः जायते। सर्वेषाम् उदाहरणानि सिद्धान्तकौमुद्यां दत्तानि सन्ति। तानि च उदाहरणानि तत्र कौमुद्यां भवद्भिः सर्वैः द्रष्टुं शक्यानि। किन्तु यावदत्र आवश्यकं, मूले अत्र लिखितम् अषष्ठ्यर्थ बहुव्रीहौ व्यभिचारः। तत्र षष्ठीपदं सप्तम्याः अपि उपलक्षणम्। उपलक्षणत्वं नाम स्वबोधकत्वे सति स्वेतरबोधकत्वम्।
अर्थात अत्र षष्ठी पदम षष्ठीं बोधयति अथ च सप्तमीम् अपि बोधयति। एवंच अषष्ठ्यर्थ बहुब्रीहि इत्यस्य षष्ठ्यर्थ सप्तम्यर्थ भिन्ने बहुब्रीहौ इत्यर्थः जायते। अर्थात षष्ठ्यर्थे यत्र बहुब्रीहि सप्तम्यर्थे वा यत्र बहुब्रीहि तत्र अस्याः व्युत्पत्तेः व्यभिचारो नास्ति। षष्ठ्यर्थ बहुब्रीहौ सप्तम्यर्थ बहुब्रीहौ च द्वयोः नामार्थयोः अभेदान्वयस्य सत्वात्। कुतः? यथा पीतम अंबरम यस्य इति यथा पीतांबरः वीरपुरुषको ग्रामः इति उभयत्रापि अस्याः व्युत्पत्तेः व्यभिचारः नास्ति। कुतः? पीतांबरः इत्यत्र एकः नामार्थः पीतपदार्थः, द्वितीय नामार्थः अंबरपदार्थः, तयोस्तावत् अभेदेनैव अन्वयः। एवंच पीता भिन्न अंबर संबंधी इति बोधः जायते। एवं प्रकारेण वीरपुरुषको ग्रामः इत्यत्रापि एकस्तावत् नामार्थः वीररूपनामार्थः, द्वितीयस्तावत् नामार्थः पुरुषरूपनामार्थः, तयोस्तावत् अभेदान्वयः। अत्रापि वीरप्रातिपदिकार्थस्य पुरुषप्रातिपदिकार्थे अभेदेन अन्वयः। एवंच वीराभिन्नः यः पुरुषः तदधारः ग्रामः तदधिकरणं ग्रामः इति बोधः जायते। अतः षष्ठ्यर्थे यत्र बहुब्रीहि सप्तम्यर्थे वा यत्र बहुब्रीहि तत्र अस्याः व्युत्पत्तेः व्यभिचारो नास्ति। किन्तु यत्र द्वितीयार्थादौ बहुब्रीहि तत्र अस्याः व्युत्पत्तेः व्यभिचारः। को व्यभिचारः इति जिज्ञासायाम् उक्तं प्राप्तोदकः ग्रामः। अत्र गतदिने अस्माभिः सामान्येन विवेचनं कृतं यत् प्राप्तम् उदकं यम्। प्राप्तम् इत्यत्र प्रथमान्तं पदम्, उदकम् इत्यपि प्रथमान्तं नपुंसकलिङ्गम्, यम् इति द्वितीयान्तं। यम् इत्यत्र कर्मणि द्वितीया। अत्र प्राप्तम् इत्यत्र प्रपूर्वकात् आपधातोः कर्तरि-यक्त प्रत्ययः। उदकम् इत्यस्य उदक अर्थः उदक पदार्थः। यम् इति कर्मणि द्वितीया। कुतः? प्राप्त कृत प्रत्ययः स प्रत्ययः कर्तरि। अतः कृता कर्तुः अभिधानं कर्मणश्च अनभिधानम्। अतः अनुक्तत्वात् यम इत्यत्र विग्रहवाक्ये कर्मणि द्वितीया। यदा अत्र समासः क्रियते बहुव्रीहि समासः स च समासः द्वितीयार्थे भवति। द्वितीयार्थश्च कर्मकारकं तच्च कर्मकारकम् इदानीं बहुव्रीहि समासेन उक्तम्। अतः कर्मवाचकात् तत्र प्रथमा विभक्तिर्भवति प्राप्तोदकः इति। यतोहि प्राप्तोदक इति शब्दस्य उदक कर्तृक प्राप्ति कर्म इत्यर्थः। अतः कर्मवाचकं प्राप्तोदक इति प्रातिपदिकं समस्तं वर्तते। किन्तु कर्मणः उक्तत्वात् समासेन तत्र इदानीं प्रथमा विभक्तिर्जाता। एवंच प्राप्तोदकः प्राप्तानन्दः एवं प्रकारेण इमे प्रयोगाः भवन्ति। अत्र इदानीं वक्तव्यं व्युत्पत्तेर्व्यभिचारः। अयं व्यभिचारः व्यपेक्षावादी प्रदर्शयति। व्यपेक्षावादम् अंगीकृत्य अत्र व्यभिचारः प्रदर्श्यते। एकार्थी भावम् अंगीकृत्य तस्य समाधानं वैयाकरणैः दीयते। न्यायमते यथा वाक्ये व्यपेक्षा भवति तथैव समासेपि व्यपेक्षा एव। एकार्थी भावः तैः नाङ्गीक्रियते। व्यपेक्षानां पृथक् पृथक् पदैः पृथक् पृथक् अर्थाः उपस्थाप्यन्ते। अर्थानां पृथक् पृथक् उपस्थितिर्भवति। यथा वाक्ये तथा समासादिवृत्तौ उपस्थित्यनन्तरं परस्परं योग्यतावशात् द्वयोः पदार्थयोः सम्बन्धः क्रियते। इयमेव सरणिः व्यपेक्षा इति उच्यते। यथा राज्ञः पुरुषः इत्यत्र राजपदार्थस्य
पुरुषपदार्थे अन्वयः तथैव राजपुरुषः इति समासेऽपि राजपदार्थस्य पृथग् उपस्थितिः पुरुषपदार्थस्य पृथग् उपस्थितिः तयोः समासेऽपि अन्वयः तैः क्रियते। अस्माकं मते तु भिन्ना स्थितिः। वाक्ये पृथग् उपस्थितिः, समासे पृथक् पृथग् अर्थानाम् उपस्थितिर्नास्ति, अपितु समस्तेन एकेन पदेन विशिष्टशक्त्या समुदायशक्त्या कश्चन एकः विशिष्टः एकः पदार्थः उपस्थितो भवति। पृथक् पृथक् उपस्थितिः सर्वैः पदैः अर्थानां न जायते, अतः एकार्थी भावः। इदानीं व्यपेक्षा भावम् अंगीकृत्य व्युत्पत्तेः व्यभिचारः कथं प्रदर्श्यते तैः तदुच्यते अस्माभिः। व्यपेक्षावादे उदक प्रातिपदिकेन पृथक् पदार्थस्य उपस्थितिः, प्राप्त इति प्रातिपदिकेन पृथक् पदार्थस्य उपस्थितिः। तत्र उदक प्रातिपदिकेन उदकार्थस्य उपस्थितिः, उदक पदार्थः उपस्थितो भवति। प्राप्त इति पदस्य यद्यपि लोके विग्रह वाक्ये प्राप्तिकर्ता इति भवति, किंतु वृत्तौ कर्तारं विहाय प्राप्त पदस्य प्राप्तिमात्रमर्थः सर्वत्र संपाद्यते। अर्थात प्राप्ति इत्यत्र प्रत्यार्थः इदानीं गतः न प्रतीयते, तस्य आवश्यकता नास्ति। कथम अग्रे वयं चर्चां कुर्मः। यथा ग्रंथकर्त्रा अत्र आपत्तिः प्रदीयते, ताम आपत्तिमहं प्रदर्शयामि। अत्र पश्यतु किमुच्यते तैः। उदक पदेन उदकार्थस्य उपस्थितिः, प्राप्त इति प्रातिपदिकेन प्राप्तिरूपायाः क्रियायाः उपस्थितिः, प्राप्ति पदार्थस्य उपस्थितिः। एवंच अत्र पदार्थद्वयम्, एकस्तावत् नामार्थः उदकार्थः, द्वितीयस्तावत् नामार्थः प्राप्तिपदस्य प्राप्तिरूपो अर्थः। अत्र इदानीम् उदक पदार्थस्य प्राप्तिपदार्थे अन्वयः वक्तव्यः। सच अन्वयः व्युत्पत्तिबलात् अभेदः स्यात्, यतो हि व्युत्पत्तिः अस्मान् आदिशति, द्वयोः नामार्थयोः अभेदेव संसर्गः, किंतु अत्र अभेदान्वयो न भवति, योग्यता एव नास्ति। यथा देवदत्तस्य पुत्रः इत्यत्र कश्चन वदति अवयवा अवयवी भाव संबंधः, शास्त्र सहस्रेणापि राज्ञः पुरुषः इत्यत्र अवयवावयवी भाव संबंधः प्रतिपादयितुं न शक्यते। संबंधस्तु पदार्थानां योग्यता वसादेव जायते। अतः उदक पदार्थस्य प्राप्ति रूप क्रियायाम् अभेदः न संभवति। तत्र तु भेदान्वयः एव। सच अन्वयः वैयाकरणनये क्रियाकर्तृभाव संबंधः, न्यायनये कर्तृता संबंधः। कर्तृता संबंधः नाम स्वनिष्ठ कर्तृता निरूपकत्व संबंधः। अर्थात प्रकृते उदकं कर्ता, तत्र कर्तृत्वमस्ति, अतः स्वनिष्ठं स्वनाम उदक पदार्थः, तन्निष्ठं यत् कर्तृत्वं कर्तृत्वस्य निरूपिका प्राप्तिः, निरूपकत्वं प्राप्तौ वर्तते। अतः अनियोग वृत्ति धर्मस्य संसर्गत्व निगदनात् अत्र अनयोस्तावत् नामार्थयोः स्वनिष्ठ कर्तृता निरूपकत्वं संसर्गः न्यायरीत्या। तत्र यैस्तावत् वैयाकरणैः द्विष्ठः संबंधः अंगीक्रियते, तन्नये कर्तृक्रियाभाव संबंधः। प्राप्ति इति क्रिया, उदकमिति कर्ता, अतः उभयोस्तावत् कर्तृक्रियाभाव संबंधः। अयं च संबंधः नैव अभेद संबंधः, अपितु भेद संबंधेव। एवंच अत्र एकस्य उदक रूप नामार्थस्य उदकस्य द्वितीयं यत् नाम प्राप्तेति नाम तदर्थः या प्राप्तिः, तस्यां प्राप्तौ स्वनिष्ठ कर्तृता निरूपकत्व संबंधेन अन्वये भेदेव संबंधः। अतः अत्र द्वयोः नामार्थयोः परस्परम् अभेदान्वयः नास्ति, अपितु भेदान्वयः दृष्टः।
अतः अत्र अषष्ठ्यर्थ बहुव्रीहौ द्वितीयार्थे बहुव्रीहौ व्युत्पत्तेः व्यभिचारः मया दृष्टः। यदि एकत्र व्युत्पत्ते व्यभिचारः संजातः तर्हि अन्यत्रापि व्यभिचारः भवितुम् अर्हति। अतः द्रोणो व्रीहि इत्यत्रापि प्रातिपदिकार्थेव प्रथमा विधीयताम्। द्वयोः प्रातिपदिकार्थयोः परिच्छेद्य परिच्छेदक भाव संबंधेन अन्वयः विधीयताम्। इष्टश्च शाब्दबोधः संभवति। अतः परिमाण ग्रहणं सूत्रे व्यर्थमेव इति व्यपेक्षावादी वदति। पुनश्च किं भवति? उदक पदार्थस्य स्वनिष्ठ कर्तृता निरूपकत्व संबंधेन प्राप्ति क्रियायां प्राप्तेश्च कर्मत्व संबंधेन ग्रामादि पदार्थे अन्वयः एवंच उदक कर्तृक प्राप्ति कर्म इति बोधः अस्मात् पदात् जायते इति व्यपेक्षावादीनां मतम्। तत्र वैयाकरणः वदति भो व्युत्पत्तेः व्यभिचारः तत्र दातुं शक्यते यत्र व्युत्पत्तेः विषयः भवति। यत्र व्युत्पत्ति विषयता एव नास्ति तस्मिन् स्थले भवता व्युत्पत्तेः व्यभिचारः दातुं न शक्यते। भवता व्युत्पत्तेः व्यभिचारः बहुव्रीहि समासे प्रदर्श्यते। समासे व्युत्पत्ति विषयता नास्ति। व्युत्पत्ति ही विभिन्नोपस्थिति विषया। यत्र भिन्ना भिन्ना पदार्थोपस्थितिर्भवति तत्र इयं व्युत्पत्तिः प्रवर्तते। समासे तु अस्माकं वैयाकरणानाम् एकार्थी भाववादीनां मते एको उपस्थितिः विशिष्टो उपस्थितिः समुदायार्थो उपस्थितिः तत्र पृथक् पृथक् पदार्थो उपस्थितिरेव नास्ति। तत्र पदार्थानाम् अन्वयः एव नास्ति। यतः एकेव पदार्थः। अतः तादृशे स्थले व्युत्पत्तेः व्यभिचारः दातुं न शक्यते। यथा राजपुरुषः इति कथ्यमाने तत्र राजपदेन पृथक् राजपदार्थः पुरुषपदेन पृथक् पुरुषपदार्थः उपस्थितः भवतीति न, अपितु राजपुरुष इति विशिष्टेन प्रातिपदिकेन समस्तेन एकेन प्रातिपदिकेन एकेव विशिष्टः अर्थः उपस्थितः भवति। स च अर्थः राजविशिष्टपुरुषः। तत्र पदार्थद्वयं नास्ति तदा अन्वयस्य स्थितिरेव नास्ति। यतोहि अन्वयशब्दस्य तत्रैव प्रवृत्तिः। यत्र पृथक् बुद्धिपूर्विका पृथक् उपस्थितिपूर्वकः संबंधः पदार्थानां भवति तत्रैव अन्वय पदस्य प्रयोगः इति नागेशः वक्ति परम लघु मंजूषायाम्। यथा एकं दृष्टान्तम् अहं वदामि। घट प्रातिपदिकेन घटत्व विशिष्टस्य घटस्य उपस्थितिर्भवति। तत्र घटघटत्वयोः परस्परं समवायः संबंधः अस्ति, किंतु शाब्दबोध दृष्ट्या अन्वयः वक्तुं न शक्यते। कुतः? तत्र विशिष्टो उपस्थितिः। तत्र घट प्रातिपदिकेन पूर्वं घटत्वस्य उपस्थितिः अनन्तरं घटस्य उपस्थितिः पश्चात् उभयोः संबन्धः इति नास्ति। तत्र एक कालावच्छेदेन घटत्व विशिष्टस्य घटस्य उपस्थितिः। अतः तत्र यद्यपि घटघटत्वयोः संबंधः अस्ति, संबंधः नैव निराक्रियते, किंतु तत्र अन्वयः अस्ति इति वक्तुं न शक्यते। यतोहि अन्वयपदस्य तत्रैव प्रयोगः यत्र पृथग् उपस्थितिपूर्वकः संबंधः भवति तत्रैव अन्वयपदस्य रूढिः इति परमलघुमञ्जूषायां वक्ति खलु नागेशः। एवञ्च अस्माकं मते प्राप्तोदकादौ वृत्तौ पृथक् पृथक् पदार्थानाम् उपस्थितिर्नास्ति। अतः अन्वयस्य आवश्यकता एव नास्ति। तत्र अन्वयः एव नास्ति। अतः तादृशे स्थले व्युत्पत्तेः व्यभिचारः त्वया वक्तुं न शक्यते। इत्थम् इदमागतम्। अस्याः व्युत्पत्तेः अस्माकं वैयाकरणानां मते समासादि स्थले व्यभिचारः प्रदातुं नैव शक्यते। क्वापि व्यभिचारः नास्ति। यदि व्यभिचारः नास्ति तर्हि यथा नीलम् उत्पलं नीलः घटः
इत्यादिषु सर्वेषु स्थलेषु द्वयोः नामार्थयोः अभेद संसर्गः भवति तद्वदेव प्रकृते यदि द्रोण प्रातिपदिकार्थमात्रे प्रथमा क्रियते तदा सुप्रत्ययस्य कश्चन अतिरिक्तः अर्थः नास्ति। अतः साक्षात् द्रोण रूप नामार्थस्य व्रीहि रूप नामार्थे अभेदान्वयः स्यात्। तथा सति द्रोणाभिन्नः व्रीहि इति शाब्दबोधः प्रसज्जेत सच शाब्दबोधः अनुभव विरुद्धः। तत्र परिच्छेदक परिच्छेद्ययोः भेद संबंधः सर्वैः अनुभूतः तत्र अभेदः वचन सहस्रेणापि वक्तुं न शक्यते किंतु तथैव प्राप्नोति। एतावता इष्टस्य शाब्दबोधस्य संपादनाय अत्र भगवता पाणिनिना सूत्रे परिमाणग्रहणं कृतम्। कृते च परिमाणग्रहणे द्रोण प्रातिपदिकात् स्वातंत्रेण परिमाण रूपे अर्थे इदानीं प्रथमा भवति। अतः स्वर्थः परिमाण सामान्यं स्वर्थस्य परिमाण सामान्यस्य यदा व्रीहि पदार्थे अन्वयः क्रियते तदा द्वयोः नामार्थयोः परस्परम् अन्वयः नास्ति। इदानीम् एकस्तावत् नामार्थः प्रत्यार्थेन अन्वेति प्रत्यार्थः परिमाणं पुनः नामार्थेन अन्वेति। अतः इयं व्युत्पत्तिः अत्र न प्रवर्तते। प्रत्यार्थ अत्र सूत्रे परिमाण ग्रहणं कृतम् इति दीक्षितस्य अभिप्रायः। तदेव अत्र उक्तम्। पश्यतु समात्पङ्क्तिः न च अषष्ठ्यर्थ बहुव्रीहौ व्यभिचारः तदा वदति एकार्थी भावाभ्युपगमात्। अस्माभिः एकार्थी भावः अंगीक्रियते तत्र भिन्ना भिन्ना पदार्थो उपस्थितिरेव नास्ति। अतः अषष्ठ्यर्थ बहुव्रीहौ अस्याः व्युत्पत्तेः व्यभिचारः प्रदर्शयितुं वक्तुं न शक्यते। इदानीं पुनः एकं दूषणं एभिः दीयते। किं दीयते? घटश्च इति प्रयोगः। अत्र घटेति एकं प्रातिपदिकं च इति द्वितीयं प्रातिपदिकम् एवञ्च प्रातिपदिकद्वयम् अत्र वर्तते। घटेति एकं प्रातिपदिकं च इति द्वितीयं प्रातिपदिकम्। अत्र बहु कालपर्यन्तम् अस्माभिः भ्रान्त्या किञ्चित् पाठितम् आसीत्। सा भ्रान्तिः शनैः शनैः अध्यापनेन गच्छति। किं कर्तुं शक्यते? तत्र किञ्चित् ज्ञातुमेव वयं पुनः पुनः पठामः पाठयामश्चेत् किं प्रायेण एकेन मां प्रति अत्र पाठितं यत् अत्र एकं प्रातिपदिकं घटेति प्रातिपदिकं च इति द्वितीयं प्रातिपदिकं चार्थः समुच्चयः घट प्रातिपदिकस्य घटत्व विशिष्टः अर्थः द्वयोः नामार्थयोः अन्वयः भवति। सच अन्वयः अभेदः नास्ति भेदान्वयः। कः अन्वयः? निरूपितत्वम् एवञ्च घट निरूपित समुच्चयः इत्यर्थः। यद्यपि वर्णनं तु सम्यक् किन्तु तथा नास्ति। एवमस्ति मंजूषां पश्यन्तु तथैव अत्र शब्दरत्नग्रन्थः एवं अस्य वर्णनं नैव विधेयम्। यद्यपि यदस्माकं तात्पर्यं तत्तात्पर्यम् अत्र वर्णयितुं शक्यते क्षतिर्नास्ति। यतोहि इदमेव अत्र प्रतिपादनीयं द्वयोः नामार्थयोः भेदान्वयः प्रदर्शनीयः। पूर्वपक्षे समाधानं तु अन्यत्। तर्हि भेदान्वयस्तु प्रदर्शितः किन्तु ग्रन्थः एवं नास्ति। वस्तुतः निपातानाम् एष स्वभावः स्वीयम् अर्थं निपातः विशेषणतया उपस्थापयति इति ग्रन्थकारः नागोजिभट्टः मंजूषायां वदति। अतः अत्र एवं वर्णनं न कार्यम्। कथं वक्तव्यं? घटश्च इत्यत्र चार्थः समुच्चयः घट इति प्रातिपदिकं तस्य घटरूपः अर्थः अर्थात् एकः पदार्थः घटः द्वितीयः पदार्थः समुच्चयः। इदानीं घटस्य समुच्चये अन्वयः नास्ति अपितु चार्थस्य समुच्चयस्य तत्र घटे अन्वयः। सच अन्वयः तत्र समुच्चयः यदि समुदायः तदा घटकत्वादि संबंधः वक्तव्यः। सच संबंधः भेदेव संबंधः। कुतः अहं वदामि? भवतां यदि संशयः अत्र शब्दरत्न ग्रन्थं पश्यतु।
अत्र लिखितं नापीति। एक बारं पश्यन्तु शब्दरत्नं। घटश्च इत्यादौ समुच्चयस्य घटे भेद संबंधेन अन्वयात्। अत्र घटस्य समुच्चये अन्वयः न वक्तव्यः, अपितु समुच्चयस्य घटे अन्वयः, स च अन्वयः भेद संबंधेन। अतः घटश्च इति द्वाभ्यां प्रातिपदिकाभ्यां भेदान्वये सति समुच्चय विशिष्टः घटः समुच्चयवान् घटः ईदृशः शाब्दबोधः जायते। प्रकृते च इति प्रातिपदिकं चार्थः समुच्चयः, तस्य चार्थस्य प्रातिपदिकार्थस्य घट रूपे प्रातिपदिकार्थे भेदान्वयः दृष्टः। अतः भवतां या व्युत्पत्तिः नामार्थयोर अभेद संसर्ग एव सा व्युत्पत्तिः अत्र व्यभिचारं याति। तस्याः व्युत्पत्तेः घटस्य इत्यत्र व्यभिचारः इति कस्यचित् नैयायिकस्य आक्षेपः। तदा उत्तरयति वैयाकरणः, भो मनमते निपातत्वावच्छेदेन सर्वेषां निपातानां द्योतकत्वम् अङ्गीक्रियते। अतः अत्र च शब्दस्य कश्चन अतिरिक्तः अर्थः नास्ति, अपितु घट प्रातिपदिके द्वेधा शक्ति वर्तते। द्वेधा त्रिधा चतुर्धा बहुधा शक्ति वक्तुं शक्यते। तत्र घटत्वावच्छिन्न घट निरूपिता एका शक्तिः, या शक्तिः सर्वत्र प्रतीयते। यत्र केवलं घट इति प्रातिपदिकम् उच्चार्यते तत्र घटः इति कथनेन घटत्वावच्छिन्नस्य घटस्य बोधः जायते। किन्तु यत्र किं भवति, च इति पदं संविभ्यारितं भवति, समीपे च इति पद चेति पदं भवति, तदा घटे अपरापि शक्तिः अस्ति, समुच्चय विशिष्ट घट निरूपिता शक्तिः। अतः घट पदे या अपरा शक्ति तया शक्त्या एव समुच्चय विशिष्टः घटः प्रतीयते। अतः तत्रापि एकेव पदार्थः, तत्र घटनिष्ठा या समुच्चय विशिष्ट घट निरूपिता या शक्तिः, तस्याः शक्तेः उद्बोधकः च शब्दः, न तु च शब्दे काचिद् अन्या समुच्चय रूपम अर्थम बोधयितुं शक्तिः वर्तते। अतः समुच्चय रूपमपि अर्थम घटपदमेव बोधयति। अर्थात अत्रापि एकस्यैव नामनः घटस्य समुच्चय विशिष्टः घटः अर्थः। समुच्चयः च शब्दस्य अर्थः, घटः घट शब्दस्य अर्थः एवं नास्ति। तत्र घट समुच्चयोः पृथग् उपस्थितिर्नास्ति, अतः अत्रापि अन्वयः नास्ति। अतः ईदृशे स्थलेपि भवता व्युत्पत्तेः व्यभिचारः वक्तुं न शक्यते। अतः किमागतम् इदानीं? बहुव्रीहि समासे व्युत्पत्तेः व्यभिचारः नास्ति, निपातस्थलेपि व्युत्पत्तेः व्यभिचारः नास्ति। सर्वत्र अस्माभिः किं दृष्टं? द्वयोः नामार्थयोः परस्परम् अभेदेव संसर्गः दृष्टः। तर्हि प्रकृते द्रोणो व्रीहि इत्यत्रापि यदि प्रातिपदिकार्थे प्रथमा विधीयते तदा द्वयोः द्रोण व्रीहि प्रातिपदिकार्थयोः परस्परम् अभेदान्वये सति द्रोणाभिन्नो व्रीहि इति अनिष्टः शाब्दबोधः प्रसज्येत। तस्य शाब्दबोधस्य अनिष्टस्य वारणाय इष्टः यः शाब्दबोधः द्रोणरूपं यत् परिमाणं तत्परिच्छिन्नो व्रीहि इति इष्टस्य शाब्दबोधस्य संपादनाय सूत्रे परिमाणग्रहणं भगवता पाणिनिना कृतं वर्तते इति दीक्षितस्य तात्पर्यं, न तु सर्वेषां तात्पर्यम्। इदानीं दीक्षितमतं प्रचलति, अतः सर्वत्र इदं योजनीयं दीक्षितस्य तात्पर्यम्। इदानीं पूर्वपक्षी इदम् अङ्गीकृतवान्, अस्तु इष्ट शाब्दबोध संपादनाय परिमाणग्रहणम् आवश्यकम्। अस्तु शाब्दबोधः विधीयतां, सच शाब्दबोधः इष्टः, किन्तु एका अत्र आपत्तिः वर्तते। का सा आपत्तिः? द्रोण प्रातिपदिकात् भवता परिमाण सामान्ये अर्थे सुप्रत्ययः आनीतः। तस्मिन् सुप्रत्यार्थे परिमाणे प्रकृत्यर्थस्य द्रोणस्य
अभेद संबंधेन अन्वयः अंगीकृतः, किंतु इदानीं यावत् क्वापि प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः नैव दृष्टः। तर्हि भवता कथं प्रकृत्यर्थ प्रत्यार्थयोः इदानीम् अभेदान्वयः क्रियते? वस्तुतः अत्र शंका अन्य दर्शनरीत्या। प्राचां वैयाकरणनये तु सर्वत्र अभेदान्वयः प्रकृत प्रत्यार्थयोः। यथा ग्रामं गच्छति, अत्र उच्यते प्राचीनैः वैयाकरणैः तत्र द्वितीयार्थः आश्रयः, तस्मिन् आश्रये ग्राम पदार्थस्य अभेदेन अन्वयः। अतः ग्रामाभिन्नः यः आश्रयः तद्वृत्तिः यः संयोगः तदनुकूलः व्यापारः। एवं शाब्दबोधः सर्वैः वैयाकरणैः प्राचीनैः सर्वत्र प्रतिपाद्यते। अतः प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः क्वापि न दृष्टः इति वैयाकरणनये, विशिष्य प्राचां वैयाकरणानां नये वक्तुमेव न शक्यते। अतः स्वयं प्रौढमनोरमायां यदा अनभिहिते कर्मणि द्वितीया इति सूत्रस्य व्याख्यानं करोति भट्टोजी दीक्षितः, तस्मिन् व्याख्यानेऽपि वदति अत्र द्वितीयार्थः आधारः, तस्मिन् आधारे प्रकृत्यर्थस्य ग्राम पदार्थस्य अभेदेन अन्वयः। अतः ग्रामाभिन्नः यः आधारः तद्वृत्तिर्यः संयोगः तदनुकूलः व्यापारः एवं विधः शाब्दबोधः तत्र स्वयं दीक्षितेन अंगीकृतः। अतः वैयाकरणनये प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः नास्ति इति वक्तुं न शक्यते। किन्तु अन्येषु दर्शनेषु दौर्लभ्यमस्ति इति कृत्वा प्रश्नः। सः पृच्छति, भो क्वापि प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः नास्ति, किन्तु सिद्धान्ते अर्थात यदा इष्ट शाब्दबोधाय परिमाणग्रहणं परिमाणार्थे भवता अंगीक्रियते तस्मिन् सिद्धान्ते अत्र परिमाणे अर्थे प्रथमा विहिता। तस्मिन् प्रथमार्थे परिमाणे प्रकृत्यर्थस्य अभेदः संसर्गः अंगीकृतः। स च अभेदः संसर्गः प्रकृति प्रत्यार्थयोः क्वापि नैव दृष्टः। अतः भवता कथम इदानीं प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः अभेद संबंधः उच्यते? तदुपरि उत्तरयति इदानीं सिद्धान्ती उत्तरं ददाति। स वदति एवं नास्ति भो, अन्यत्रापि मीमांसा दर्शने अस्माभिः प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः दृष्टः वर्तते। प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः नास्ति इति वक्तुं न शक्यते। कुत्र अन्वयः दृष्टः इदानीं वदति। यथा तत्र ऐन्द्रं हविः इति प्रयोगः, सास्य देवता इति सूत्रं वर्तते। अनेन सूत्रेण अण प्रत्ययः विधीयते। स च अण प्रत्ययः कुत्र भवति? स च अण प्रत्ययः देवता संबंधी द्रव्ये। अत्र मतद्वयमस्ति, क्रमशः वदामि। एकं मतम् इदमस्ति, देवता विशिष्टे द्रव्ये अण पदस्य शक्तिः। यथा इंद्रः देवता अस्य इति ऐन्द्रम् ऐन्द्र इति प्रातिपदिकं भवति। विभक्ति कार्ये ऐन्द्रम् इति पदम्। ऐन्द्र इति इत्यत्र यस्तावत् अण प्रत्ययः प्रकृतिः इंद्र इति प्रातिपदिकं, यतो हि तद्धिताः सुबन्तात् जायन्ते, किन्तु प्रायेण सर्वेषां तद्धितानां प्रकृतिः प्रातिपदिकमेव, सुबन्तं प्रकृतिर्नास्ति। क्वचित् क्वचित् वर्तते। यथा बहुच इत्यत्र सुबन्तात् इति उक्तं। यत्र सुबन्तम् इति उक्त्वा तद्धितः विधीयते तत्र तद्धितस्य उद्देश्यं प्रकृतित्वं सुबन्ते। अन्यथा ज्ञाप्रातिपदिकात् इति सूत्रम् अधिकृत्य सर्वे तद्धित प्रत्ययाः जायन्ते। अतः यद्यपि भवन्तः ते तद्धिताः सुबन्तात् जायन्ते, किन्तु सुबन्तानि प्रकृतयः इति न, प्रकृतिस्तावत् प्रातिपदिकमेव। किन्तु कश्चन न्यायः वर्तते, कालान्तरे वयं पाठयामः। स्वार्थेन परिपूर्णं पदम् अर्थान्तरम् आकाङ्क्षे इत्यरीत्या तत्र सार्थकाः तद्धिताः सुबन्तात् जायन्ते,
तावन मात्रेण सुबन्तं प्रकृतिरिति न प्रकृतिस्तावत् प्रातिपदिकमेव। अतः अत्र प्रकृति इंद्र इति प्रकृत्यर्थः इंद्रः। अण इति प्रत्ययस्य यदा विशिष्टे शक्ति देवता संबंधी द्रव्ये देवता विशिष्टे द्रव्ये तत्र अण प्रत्यार्थैक देशे देवतायां तत्र जतो हि अण प्रत्ययस्य तावत् पर्यन्तम् अर्थः देवता विशिष्टं द्रव्यम्। अतः पदार्थः अत्र भवति देवता विशिष्टं द्रव्यं किन्तु पदार्थैक देशः देवता। तस्मिन् देवता पदार्थे इंद्र पदार्थस्य अभेदे प्रत्यार्थे देवतायां तत्र अभेदान्वयः दृष्टः वर्तते। यथा देवतार्थक तद्धित स्थले प्रकृति प्रत्यार्थयोः प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः तथैव द्रोणः इत्यत्रापि प्रकृति प्रत्यार्थयोः द्रोण परिमाणयोः यदि अभेदान्वयः क्रियते तदा क्षतिर्नास्ति। अयम् अभेदान्वयः अन्यैरपि दार्शनिकैः मान्यः वर्तते। अतः अस्माभिरपि यत्र प्रकृत्यर्थ प्रत्यार्थयोः अभेदान्वयः कर्तुं शक्यते। जैसा मते यदि भवता उच्यते पदार्थिक देशे अन्वयः तदा ते वदन्ति देवतायां द्रव्ये च अणपदस्य शक्तिः। अस्यां स्थितौ प्रकृत्यर्थस्य इंद्रस्य तत्र देवता पदार्थे यतो हि अणि एका एव शक्तिः खंड शक्तिः सा एव शक्तिः स्वातन्त्रेण देवतामपि उपस्थापयति अथ च द्रव्यमपि उपस्थापयति। अतः उपस्थिति काले उभयोः विशेष्यत्वात् पदार्थत्वम्। अतः देवतापि पदार्थः द्रव्यमपि पदार्थः। अतः प्रकृत्यर्थस्य इंद्रस्य अणप्रत्यार्थे देवतायाम् अभेदेन अन्वयः। एवञ्च इंद्राभिन्न देवता पुनश्च देवता संबंधी द्रव्यम तत्र द्रव्ये अन्वयः देवतायाः उद्देश्य विधेय भाव संबंधेन। एवञ्च इंद्राभिन्न या देवता तत्संबंधी द्रव्यम ऐन्द्र इति प्रातिपदिकस्य अर्थः भवति। अतः देवतार्थक तद्धित स्थले यथा प्रकृत्यर्थ प्रत्यार्थयोः इंद्र देवतयोः अभेदान्वयः तथैव द्रोणो ब्रीहि इत्यत्र द्रोणः इत्यत्र या खलु प्रकृतिः यश्च प्रत्ययः सु इति तयोः यौ अर्थौ द्रोण परिमाणे तयोः द्रोण परिमाणयोः परस्परम् अभेदान्वयः क्रियते चेत् तदा तत्र अक्लिप्त कल्पना नास्ति, क्वचित् कल्पना तथा विधा कृता वर्तते। तादृशः अन्वयः अस्माभिः दृष्टः वर्तते। अतः एव नहीं तदेव प्रमाणं विशिष्टे शक्ति स्वीकारे तत्र एकदेशान्वयः। अतएव तत्र तदेव गौरवम् अत्र मानम्। अतएव तैः किमुच्यते तत्र खंड शक्तिर्भवेत्। विशिष्टे शक्तिः स्वीक्रियते तदा तत्र पदार्थिक देशे अन्वयः। तदेव दूषणम् अन्यत् किं भवेत् तत्र दोषः तु नास्ति वा। न च सिद्धान्तेऽपि प्रकृति प्रत्यार्थयो अभेदान्वयः दुर्लभः अन्यत्रादृष्टत्वादिति वाच्यं न च वाच्यं। कुतः देवतार्थक तद्धितादौ दृष्टत्वादिति भावः। एतावत्पर्यन्तं मूलं पठितम्। इदानीं शब्दरत्नं पठित्वा पुनः मूलं पठामः यतो हि अस्य शब्दरत्नग्रन्थः अवशिष्टः। अस्तु इदानीं तत्र यत्र शब्दरत्नः अस्माभिः त्यक्तः ततः आरभ्य भवतापि उद्घाटनीयः शब्दरत्नग्रन्थः इदानीं। तत्र व्युत्पत्तिः मूले उक्ता आसीत् नामार्थयोः अभेद संसर्ग एव। इदानीं यथा अस्माभिः उक्तं नामार्थयोः इत्यस्य कः अभिप्रायः। यदि त्रिधा अभिप्रायः वक्तुं शक्यते कः कः पुनरेकवारम् अहं वदामि। नाम्नः अर्थः नामार्थः, नाम्नः अर्थः नामार्थः, नामार्थश्च नामार्थश्च इति एक शेषः नामार्थविति। अयं सिद्धांत पक्षः। तत्र
अन्यौ द्वौ पक्षौ वर्तेते यौ ग्राह्यौ नास्तः तौ च पक्षौ कौ इति जिज्ञासायां भैरव मिश्रेण किंचित प्रतिपादितम्। एका व्युत्पत्तिः एवं कर्तुं शक्यते नामनः अर्थौ नामार्थौ एकशेषं विनैव नामनः अर्थौ अर्थात एकस्य नामनः एकस्य प्रातिपदिकस्य यौ द्वौ अर्थौ तयोः परस्परमन्वयः तदा वदति इयं व्युत्पत्तिः तु सर्वथा हेया। इयं व्युत्पत्तिः अत्र धर्तुं न शक्यते। कुतः? पुष्पवन्तौ इत्यत्र दोषः। अत्र पुष्पवन्त इति यत् प्रातिपदिकम् एकस्य प्रातिपदिकस्य द्वौ अर्थौ वर्तेते दिवाकर निशाकरौ तयोरपि अत्र परस्परम् अभेदान्वयः स्यात्। किन्तु यः दिवाकरः स एव निशाकरः, यः निशाकरः स एव दिवाकरः एवं नास्ति। उभयोः भेदः सर्वानुभवसिद्धः। एकस्तावत् निशाकरः एकस्तावत् दिवाकरः उभयोः कथम भेदः। किन्तु यदि व्युत्पत्तेः एवं स्वरूपं स्यात् नामनः अर्थौ अर्थात एकस्य प्रातिपदिकस्य यौ द्वौ अर्थौ तयोः परस्परम अभेदान्वयः तदा तु पुष्पवन्तौ इति एकेन प्रातिपदिकेन उपस्थापितयोः द्वयोः दिवाकर निशाकरयोः पदार्थयोः अभेदान्वयः स्यात्। स च अभेदान्वयः नेष्यते। अतः नाम्नः अर्थौ नामार्थौ एवं व्युत्पत्तिः कर्तुं न शक्यते। अपरा व्युत्पत्तिः एवमपि भवितुमर्हति। तर्हि अत्र दोषवारणाय नाम्नोः अर्थौ नामार्थौ नाम्नोः इत्यत्र द्विवचनम् अर्थात द्वयोः प्रातिपदिकयोः यौ द्वौ अर्थौ तयोः परस्परमन्वयः एवं व्युत्पत्तिः कर्तुं शक्यते। किं? तदा वदति एवमपि व्युत्पत्तिः न सम्यक्। कुतः? इदानीं यद्यपि इयं व्युत्पत्तिः ईदृशी व्युत्पत्तिः क्रियते तदा पुष्पवन्तौ इत्यत्र दोषः नास्ति। यतो हि दिवाकर निशाकरौ विभिन्नाभ्यां प्रातिपदिकाभ्याम् उपस्थापितौ नैव वर्तेते। अतः अत्र अभेदान्वयः आपादयितुं न शक्यते। अत्र दूषणं नास्ति। किन्तु ईदृशः अर्थः समासेन अवगन्तुं शक्यते न वा इति विचारणा। कुतः? अत्र नाम्नोः इति द्विवचनेन द्वित्वं विवक्षितम्, किन्तु द्विवचनान्तेन साकं समासः एव न भवति प्रयोजनाभावात् इति वदति भैरव मिश्रः। अयं विचारः भूषणसारे कृते वर्तते। तत्र किमुक्तं? तत्र वृत्तौ अभेदैकत्व संख्या प्रतीयते। का संख्या प्रतीयते? अर्थात यथा राजपुरुषः इत्यत्र राज्ञः पुरुषः राजपुरुषः, राज्ञोः पुरुषः राजपुरुषः, राज्ञां पुरुषः राजपुरुषः। तत्र एकवचनान्तेन द्विवचनान्तेन बहुवचनान्तेन वा समासः क्रियताम्। तत्र एकत्वं द्वित्वं बहुत्वं विशिष्य नैव प्रतीयते। तत्र अभेदैकत्व एकत्वमेव प्रतीयते। अर्थात राजसंबंधी पुरुषः तावन्मात्रस्य प्रतीतिः। द्वित्व विशिष्टः राजा, तृत्व विशिष्टः राजा यत्नं विना तु न प्रतीयते। अतः अत्र नाम्नोः अर्थौ इति द्विवचनान्तेन समासे क्रियमाणेपि द्वित्वस्य प्रतीतिर्न भवति। एतावता अत्र नाम्नोः अर्थौ नामार्थौ इयमपि व्युत्पत्तिः प्रयोजनाभावात् कर्तुं न शक्यते। अतः का सा व्युत्पत्तिर्भवेत्? तदात्र वदति नाम्नः अर्थः नामार्थः इति पृथक् एकः नामार्थः, पुनः नाम्नः अर्थः नामार्थः, पुनः षष्ठी तत्पुरुषः, द्वयोः इदानीम् एकशेषः। नामार्थश्च नामार्थश्च इति नामार्थौ तयोः नामार्थयोः। एवञ्च अर्थः भवति एकस्य नाम्नः जः अर्थः तस्य अर्थस्य द्वितीयस्य नाम्नः जः अर्थः तस्मिन् अर्थे अभेदान्वयः। पुष्पवन्तौ इत्यत्र द्वौ नामार्थौ वर्तेते, किन्तु एकस्य नाम्नः निशाकरः अर्थः अपरस्य नाम्नः दिवाकरः अर्थः इति नास्ति। एकस्यैव नाम्नः द्वौ अपि अर्थौ वर्तेते इति कृत्वा परस्परम् अभेदान्वयः नास्ति। अतः नामार्थयोर अभेदेव संसर्गः इत्यत्र
नामार्थयो इत्यत्र षष्ठी तत्पुरुषद्वयानन्तरम् एकशेषं कृत्वा नामार्थमिति रूपं सम्पादनीयं तदा एव नीलम् उत्पलं नीलो घटः इत्यादिषु अस्याः व्युत्पत्तेः प्रवृत्तिः पुष्पवन्तौ इत्यत्र अप्रवृत्तिश्च सिद्ध्यति एव तदेव वदति इदानीं पठतु नामार्थश्च इत्येकशेषः अभेद संसर्गिति अयं विषयः सावधानेन चेतसा सर्वैः श्रोतव्यम् यतो हि महान् खलु विषयः यद्यपि सर्वोऽपि विषयः अत्रैव ज्ञातुं शक्यते इति न तथापि अहं प्रयते कथं भवतां ज्ञानं भवेत् मूले एकः विषयः उक्तः आसीत् द्रोणप्रातिपदिकात् परिमाण विशेषवाचकात् द्रोणप्रातिपदिकात् परिमाण सामान्ये अर्थे सुप्रत्ययः जातः पुनः प्रकृत्यर्थः द्रोणपदार्थः सुप्रत्ययार्थे परिमाण सामान्ये अभेद संसर्गेण अन्वेति इत्युक्तम् आसीत् मूले। इदानीं प्रश्नः भवति भो अभेद संसर्गः कथमुच्यते मनमते संबंधः द्विष्टः भवति यदा द्वयोः परस्परं भेदः तयोः यदा वैशिष्ट्यं सम्पादनीयं तदा वैशिष्ट्य सम्पादनाय सम्बन्धः आश्रियते तत्रैव सम्बन्धः भवति यत्र भेदेव नास्ति तत्र सम्बन्धः मनमते न भवति एकस्मिन् कथं सम्बन्धः यथा राजपुरुषः अत्र एकः राजपदार्थः द्वितीयः पुरुषपदार्थः तयोः परस्परं भेदः गृहीतः इदानीं द्वयोः यदा वैशिष्ट्यं सम्पादनीयं राजविशिष्टः पुरुषः इति बुद्धिः सम्पादनीया तदा स्वस्वामिभावसम्बन्धः अस्माभिः आश्रियते यत्र तु एकेव पदार्थः तत्र भेदेव नास्ति यदा भेदः नास्ति तथा संसर्गः वक्तुं न शक्यते अतः अभेदः संसर्गः नास्ति अतः अभेद संसर्गेण अन्वयः इति यद् भवतां वचनं तद्वचनं संगतं न भवति अभेदस्य सम्बन्धत्वाभावात् अर्थात् अभेदः वैयाकरणनये सम्बन्धः नास्ति नैयायिकाः यथा भेदे सम्बन्धम् अङ्गीकुर्वन्ति तथा अभेदेपि सम्बन्धम् अङ्गीकुर्वन्ति कारणं वर्तते यथा दण्डी इत्यत्र विशिष्ट बुद्धिर्भवति विशिष्ट बुद्धि सर्वदा संबंधावगाहिनी या विशिष्ट बुद्धि सा संबंधावगाहिनी यथा दण्डी इति बुद्धि इति व्याप्तिः तेषां नैयायिकानां यत्र यत्र विशिष्ट बुद्धिर्भवति तत्र तत्र अवश्यं संबंधः विषयो भवति इति नियमः वर्तते अतः दण्डी इत्यत्र यथा दण्ड विशिष्टः बुद्धिः तथैव नीलो घटः इत्यत्रापि नील विशिष्टः घटः इति बुद्धिर्जायते अतः या बुद्धि सा संबंधावगाहिनी अतः अत्रापि कश्चन संबंधः भवेत् सच संबंधः स्वत्वादि न संभवति इति कृत्वा अभेदेव संबंधः तैः कल्प्यते किन्तु वैयाकरणमते संबंधस्य द्विष्ठत्वं भेदे सत्येव संबंधः यत्र भेदः नास्ति तत्र संबंधः नास्ति इति वैयाकरणानाम् उद्घोषः तर्हि अभेद संसर्गेण अन्वयः अभेदस्य संसर्ग कथनं न युक्तम् अभेदः भवेन्न किन्तु अभेदः संसर्ग इति कथम् उच्यते इदानीं दोषः आगतः तदुपरि तत्र पूर्वं तु अभेदः कथं न संसर्गः अभेद संसर्गेण इत्यस्य को अभिप्रायः इति अभिप्रायम् उक्त्वा अस्य दोषस्य समाधानम् अत्र हरिदीक्षितेन प्रदीयते सर्वादौ इदं प्रतिपादनीयम् अभेदः न संबंधः तत्र इदानीं दृष्टान्तं ददाति भाष्यं प्रमाणयति प्रमाणरूपेण भाष्यं ददाति यत् अभेदः न संबंधः भाष्ये एकं वाक्यमागतं राहोः शिरः अत्र राहोः शिरः इत्यत्र राहु इति प्रातिपदिकात् संबंधे अर्थे षष्ठी जाता
षष्ठीम आदाय राहोः शिरः इति प्रयोगः संजातः भाष्यकारेण कृतः। यथा राज्ञः पुरुषः इत्यत्र स्वस्वामिभाव संबंधे अर्थे तत्र षष्ठी जाता अतएव राज्ञः पुरुषः इति प्रयोगः भवति, तथैव राहोः शिरः इत्यत्रापि संबंधे अर्थे षष्ठीं कृत्वा राहोः शिरः इति प्रयोगः भाष्यकृता पतंजलिना कृतो वर्तते। तत्र आशंका कृता भगवता भाष्यकृता, तत्र कंठरवेण सा आशंका तथा अस्ति नास्ति इति भवता तत्रत्यं भाष्यं द्रष्टव्यं। वस्तुतः इदं भाष्यम् आद्यन्तवद् एकस्मिन् इति सूत्रस्थम्। तत्र भाष्ये अभिप्रायः तथा अस्ति, तादृशी पंक्तिर्भवेत् न वा भवेत्, भवता अपि तद्भाष्यम् अवश्यं द्रष्टव्यम्। अतः तत्र शंका भवति इदानीं राहोः शिरः इत्यत्र संबंधे षष्ठी, संबंधस्तावत् भेदे सत्येव भवति, अत्र भेदः एव नास्ति। पौराणिकी कथा भवता सर्वैर्भवता ज्ञायते एव, भवद्भिः सर्वैः ज्ञायते यत् एकमेव शिरः राहुपदेन उच्यते, अर्थात तस्य शरीरस्य भागद्वयं भगवता विष्णुना कृतं। तत्र शिरः भागः राहुपदवाच्यतांगतः, अर्थात तत्र शिरः पदार्थः राहुपदार्थस्य भिन्नः न। यस्तावत् राहुपदार्थः स एव शिरः पदार्थः, उभयोः ऐक्यं तत्र भिन्नः भिन्न। यथा राज्ञः पुरुषः इत्यत्र राजपदार्थः भिन्नः पुरुष पदार्थस्य भिन्नः, तदवत् राहोः शिरः इत्यत्र भिन्नः भिन्नः पदार्थः नास्ति। तत्र पदं तु भिन्नं भिन्नं, राहु इति पदं भिन्नं, शिरः इति शिरस् इति प्रातिपदिकं भिन्नं, तावत्तु अंगीक्रियते। किंतु उभाभ्यां प्रातिपदिकाभ्यां वाच्यः अर्थस्तावत् एक एव, तत्र शिरः पदार्थः। तर्हि यदा भेदेव नास्ति तदा संबंधः नास्ति, अतः कथं संबंधे षष्ठी? यदा संबंधे षष्ठी नास्ति तदा राहोः शिरः इति प्रयोगः कथं सिद्ध्यति इति भाष्यकारस्य तत्र चिंता जाता। तदा उक्तं भाष्यकारेण काचित् कल्पना कृता। तत्र उक्तं भो अत्र औपाधिकः भेदः अंगीक्रियते। औपाधिकः भेदः इत्यस्य को अर्थः? उपाधिगतः भेदः उपधेये आरोप्यते। यथा स्फटिकं श्वेतवर्णं भवति, किंतु जपाकुसुम संपर्के तस्य लौहित्यं तत्र प्रतीयते, अतः लोहितः स्फटिकः ज्ञायते। तदवत् तत्र शिरः पदार्थस्य यस्तावत् उपाधिः कालः, तत्रत्यः भेदः कालगतः भेदः अत्र उपधेये शिरः पदार्थे आरोप्यते। अतः एकमपि शिरः इदानीं भिन्नं जातम्। एकम् अवयवी रूपम्, अपरस्य अपरं शिरः अवयव रूपम्। कथं? यदा भगवता शिरसच्छेदनं कृतं तच्छिरः तत्र भ्रमति। तत्र एकस्मिन् क्षणेपि अस्ति, द्विक्षणेपि अस्ति, दिवसेपि अस्ति, मासेपि अस्ति। अर्थात तस्य शिरसः आधारः एका घटी अपि वर्तते, संपूर्णः दिवसः अपि वर्तते। अर्थात तदेव एकं शिरः घट्याद्यवच्छिन्नं दिवसाद्यवच्छिन्नमपि भवति। अत्र पश्यतु, तस्य शिरसः उपाधिः घटीरूपः कालः, क्षणरूपः कालः, अथ च दिवसरूपः कालोऽपि वर्तते। अतः यद्यपि उपधेयम् एकं शिरः, किंतु तस्य यः उपाधि घटीरूपः कालः, दिवसरूपः कालः, तत्र भेदः वर्तते। तत्र अवयवावयवी भावः वर्तते। यतो हि बहूनां क्षणानां समूहः तत्र दिवसः, अतः दिवसरूपः कालः तत्र अवयवी, तस्य अवयवः क्षणादिकालः। अतः उपाधौ भेदः वर्तते, उपाधौ अवयवावयवी भावः वर्तते। एवंच
तत्र क्षणादि अवच्छिन्नं शिरः भिन्नं क्रियते। यथा घटाकाशं भिन्नं पटाकाशं भिन्न एकमपि आकाशम् उपाधिभेदेन भिन्नं भिन्नं भवति, तद्वत् एकमपि शिरः तत्र क्षणभेदेन भिन्नं भवति, दिवसभेदेन भिन्नम्। आहत्य किं जातं? वस्तुतः क्षणरूपः यः कालः, दिवसरूपः यः कालः, शिरसः उपाधिः, तत्र भेदः, तत्र अवयवावयिभावसम्बन्धः, तत्रत्यः भेदः, तत्रत्यः अवयवावयिभावः उपधेये शिरसि आरोप्यते। एवञ्च क्षणावच्छिन्नं शिरः इदानीं शिरः पदवाच्यं, दिवसावच्छिन्नं तदेव शिरं भिन्नं सत् राहुपदवाच्यम्। एवञ्च अवयवी भवति। अतः राहुपदार्थः दिवसाद्यवच्छिन्नं शिरः तत्र अवयवी, क्षणाद्यवच्छिन्नं शिरः पदवाच्यं तदेव शिरम् अवयवः। अतः उभयो इदानीम् अवयवावयिभावः संवृत्तः। तस्मिन् च अवयवावयिभावे अत्र षष्ठी इति भाष्यकृता प्रोक्तं वर्तते। अत्र पश्यन्तु, अत्र किं जातम्? उपाधिगतः भेदः उपधेये शिरसि आरोपितः, भेदे सति अवयवावयिभावः कल्पितः, तस्मिन् च अवयवावयिभावे षष्ठी साधिता। तथा सति राहो शिरः इति प्रयोगस्य साधुता भाष्यकृता प्रतिपादिता वर्तते। यदि अभेदः संबंधः स्यात् तर्हि उपाधिगतं भेदम् आदाय अवयवावयिभावं परिकल्प्य षष्ठी साधनं भाष्यकृतः व्यर्थं स्यात्, यतो हि अभेदे एव षष्ठी सिद्ध्यति। अतः अभेदः न संसर्गः। अभेदस्य संसर्गत्वे तत्र औपाधिकं भेदमादाय षष्ठी साधन परं भाष्यम् असंगतं स्यात्। अतः अस्माद् भाष्यात् ज्ञायते यत् अभेदः न संसर्गः। अतः कथं भवता उक्तम् अभेद संसर्गेण तत्र प्रकृत्यर्थः प्रत्यार्थे अन्वेति इति प्रश्नः। किंच अब राहु शिरः इति वक्तुं शक्यते, प्रयोगः अस्ति इति न वा। यदि उपाधिगतः भेदः न आनीयते तदा शिरः एव राहु इति उच्यते एव। कथने तु छत्र नास्ति, शिरः एव राहु। वस्तुतः तु तत्तु प्रतिपादनीयमेव, किन्तु राहो शिरः इति कथं भवति तत्रैव चिन्ता। राहु शिरः इति कथने तु कश्चन क्लेशः एव नास्ति। किंच अपरमपि दूषणं दीयते। अत्र भैरव मिश्रेण किञ्चिदुक्तं भवतां निदर्शनाय। अत्र उच्यते यदि अभेदः संसर्गः स्यात् यथा स्वस्वामी भाव संबंधः, अतएव नीलो घटः इत्यत्र राज्ञः पुरुषः इत्यत्र षष्ठी। यदि अभेदः संसर्गः तदा नीलो घटः इत्यत्र अभेदे संबंधे अत्रापि षष्ठी स्यात्। अतः अभेदो न संसर्गः इति महान् विचारः एकः ग्रन्थः अस्ति। तत्र लखनऊ परिसरे अस्माभिः प्राप्तः इदानीमपि अस्ति। यद्यपि अभेदस्य संसर्गत्वं नागोजी भट्टेन खण्डितं, तथापि अभेदस्य संसर्गत्वं संभवति। यानि च दूषणानि नागेशेन दत्तानि तानि सर्वाणि दूषणानि तत्र अपाकृतानि तस्मिन् ग्रन्थे। कस्यचित् महतः वैयाकरणस्य ग्रन्थः मम पार्श्वे अस्ति। तत्र कश्चन महान् विचारः। तत्र एके आचार्याः सन्ति, आचार्याः भारतभूषण त्रिपाठीवर्याः। तैः पुस्तकं तदानीतम् आसीत्, तैः दत्तम्, अत्र भवान् पठतु एकवारम् इति कृत्वा, किन्तु तत् पुस्तकमपि वर्तते क्वचित्। अस्तु, एवम् इदानीम् अतः अभेदः न संसर्गः इति सिद्ध्यति। अत्र भैरवी टीकायाम् अन्येपि विचाराः सन्ति। तत्र महान् विचारः, ते विचाराः भवद्भिः पठनीयाः। अतः यदि अभेदः न संसर्गः तर्हि अभेद संसर्गेण अन्वयः कथम् इति प्रश्नः। तस्य समाधानं ददाति। वस्तुतः अभेदः संसर्गः नास्ति, अपि तु कश्चन संसर्गः अभेद पदेन व्यवह्रियते। स च संसर्गः कः अत्रापि भवद्भिः अवधेयम्। किमस्ति? एभिरुच्यते इतर संबंधा अनवच्छिन्न विशेष विशेषण भाव संबंध
अभेद पदेन उच्यते। पश्यतु अत्र अहं सर्वं वदामि। वस्तुतः मनोरमा ग्रन्थं पठित्वा पूर्णता न भवति। अयं विषयः भवतां कृते अहं वदामि, अयं विषयः सम्यक् पठनीयश्चेत् वैयाकरण सिद्धांत लघुमञ्जूषायाः सुबन्त प्रकरणम् अवश्यं द्रष्टव्यम्। तत्र महान् विचारः नागोजी भट्टेन कृतः। अभेदः संसर्गः नास्ति, तथापि इतर सम्बन्धानुच्छिन्न विशेष विशेषण भावः अभेद पदेन उच्यते। तस्य कः अभिप्रायः इदम् उच्यते इदानीम्। एवमस्ति, पश्यतु। राज्ञः पुरुषः इत्यत्र राजपदार्थः विशेषणं पुरुषपदार्थस्य विशेष्यः। अतः अत्र विशेष्य विशेषण भावः वर्तते। अपरञ्च इदम् अवगन्तुं शक्यते, राज्ञः पुरुषः इत्यत्र पुरुषपदार्थः विशेष्यः, राजपदार्थः विशेषणं चेत् राजपदार्थे विशेषणता प्रकारता पुरुषपदार्थे विशेष्यता। अतः राजपदार्थे अत्र या विशेषणता या प्रकारता सा किंचित धर्मावच्छिन्ना किंचित संबंधावच्छिन्ना वक्तव्या। यतो हि विशेष्यता कदाचित धर्मावच्छिन्ना भवति, कदाचित धर्मावच्छिन्ना न भवति, किंतु संबंधावच्छिन्ना तु न भवति इति नैयायिकैः उच्यते। विशेष्यता धर्मावच्छिन्ना भवति न भवति उभयमपि अस्ति। यदा विशेष्यता धर्मावच्छिन्ना तदा धर्मिता पदेन उच्यते। निरवच्छिन्ना विशेष्यता विशेष्यता एव। निरवच्छिन्ना विशेष्यता सावच्छिन्ना विशेष्यता कुत्र पश्यतु। नीलो घटः इत्यत्र यदा नीलपदार्थः विशेषणं तदा नीलपदार्थनिष्ठ विशेषणता निरूपित घट पदार्थ निष्ठा जा विशेष्यता सा घटत्वावच्छिन्ना, अतः सा धर्मिता उच्यते। किंतु यदा केवलं घटः इति उच्यते तत्र घटत्व विशिष्टः घटः इति उपस्थितिः। यदा तु घटत्वनिष्ठ प्रकारता निरूपित घटनिष्ठा विशेष्यता तदा विशेष्यतायाः अवच्छेदकः कश्चन धर्मो नास्ति। अतः इयं विशेष्यता मात्रम् एवं शास्त्रे वर्णितमस्ति। विशेष आहत्य किमायातम् विशेष्यता धर्मावच्छिन्नापि भवति निरवच्छिन्नापि भवति। यदा धर्मावच्छिन्ना विशेष्यता सा धर्मिता, निरवच्छिन्ना विशेष्यता विशेष्यता एव। किंतु विशेष्यता संबंधावच्छिन्ना न भवति, किंतु विशेषणता धर्मावच्छिन्नापि भवति संबंधावच्छिन्नापि भवति। यथा राज्ञः पुरुषः इत्यत्र पुरुषनिष्ठाया विशेष्यता तादृश विशेष्यता निरूपिता राजपदार्थ निष्ठाया विशेषणता सा विशेषणता राजत्व धर्मावच्छिन्ना स्वस्वामी भाव धर्मावच्छिन्ना न्यायमते स्वत्व संबंधावच्छिन्ना। अतः नैयायिकाः किं वदन्ति? स्वत्व संबंधावच्छिन्ना राजत्वावच्छिन्ना राजनिष्ठाया प्रकारता तादृश प्रकारता निरूपिता पुरुषत्वावच्छिन्न पुरुषनिष्ठाया विशेष्यता तादृश विशेष्यता सालिबोधः इति नैयायिकानां बोधप्रकारः। अस्माभिस्तु यदा उच्यते तदा स्वस्वामी भाव संबंधावच्छिन्ना राजत्वावच्छिन्ना राजनिष्ठाया विशेषणता तादृश विशेषणता निरूपिता पुरुषत्वावच्छिन्ना पुरुषनिष्ठाया विशेष्यता तादृश विशेष्यता सालिबोधः एवं प्रकारेण बोधप्रकारः। तर्हि पश्यतु, नीलो घटः एकं वाक्यं, राज्ञः पुरुषः इति द्वितीयं वाक्यं। राज्ञः पुरुषः इत्यत्र राजनिष्ठा विशेषणता, नीलो घटः इत्यत्र नीलपदार्थनिष्ठ विशेषणता। तत्र राज्ञः पुरुषः इत्यत्र राजपदार्थनिष्ठा जा विशेषणता सा संबंधावच्छिन्ना। केन संबंधावच्छिन्ना? स्वस्वामी भाव संबंधावच्छिन्ना। किंतु नीलो घटः यत्र अभेदः वर्तते तत्र घटनिष्ठ विशेष्यता निरूपिता नीलनिष्ठाया प्रकारता सा प्रकारता नीलत्व धर्मावच्छिन्ना अस्ति, किंतु यत् किंचित संबंधावच्छिन्ना नास्ति। विशेषणतायाः नियामकः कश्चन इतर संबंधः नास्ति। अतः यत्र
इतर संबंधा अनवच्छिन्न विशेषणता तादृश विशेषणता घटितः विशेष विशेषण भाव संबंधः अभेद पदेन व्यवह्रियते इति वैयाकरणानाम् अभिप्रायः। किंतु भो ग्रंथे इदमेव लिखितम् किंतु अनेन प्रतिपादनेन संदेहस्य निवृत्तिर्न भवति। अभेदस्य स्थाने भवद्भिः इतर संबंधानवच्छिन्न विशेष विशेषण भावः आनीतः स तु संबंधः उच्यते। यदि अभेदः तर्हि विशेष विशेषण भाव संबंधः कथं? प्रश्नः तु तत्रैव तिष्ठति। इदानीं भवता उक्तम् अभेदः संसर्गः नास्ति, भेदे सत्येव संसर्गः। इदानीम् उच्यते यत्र इतरः स्वस्वामी भाव संबंधः नास्ति, शुद्धः विशेष विशेषण भावः स एव अभेद पदेन उच्यते। किंतु विशेष विशेषण भावः संबंधस्तु अस्ति, तर्हि अभेदे कथं सोऽपि संबंधः? एतस्य उत्तरं नागेशेन सम्यक् दत्तम्। अत्र नूतनं किञ्चित् नोच्यते। तत्र मञ्जूषायां तैः उक्तं वस्तुतः किमस्ति, भेदे सत्येव विशेष विशेषण भावः, किंतु क्वचित् वास्तविकः भेदः। यथा राज्ञः पुरुषः इत्यत्र वस्तुतः भेदः वर्तते, किंतु नीलो घटः इत्यत्र भेदः नास्ति। तथापि तत्र प्रकारतावच्छेदकः धर्मः नीलत्वं, विशेष्यतावच्छेदको धर्मः घटत्वं, प्रकारता विशेष्यतावच्छेदक धर्मयोः परस्परं यः भेदः धर्मगतः भेदः धर्मिणी आरोप्यते। एवंच धर्मगतः भेदः यदा धर्मिणी आरोप्यते तदा भेदः आगतः। तादृशम् आरोपितं भेदमादाय यत्र विशेष विशेषण भाव संबंधः सैव संबंधः अभेद पदेन उच्यते। अतः नीलो घटः इत्यत्रापि भेदः, किंतु धर्मिणः भेदः नास्ति, अपितु प्रकारता विशेष्यतावच्छेदकयोः नीलत्व घटत्वयोः यस्तावत् भेदः अनुभूतः सैव भेदः धर्मिणी आरोप्यते। आरोपितं भेदमादाय यत्र विशेष विशेषण भावः स एव अभेद संसर्गेण उच्यते, अभेद पदेन व्यवह्रियते। अपरोपि विषयः तत्र प्रतिपादितः, किंतु यत्र सर्वथा भेदः नास्ति, यथा घटो घटः। घटो घटः इत्यत्र तत्र प्रकारः स एव विशेष्यः स एव, प्रकारतावच्छेदकमपि घटत्वं विशेष्यतावच्छेदकमपि घटत्वं। यत्र प्रकारता विशेष्यतावच्छेदकयोरपि भेदः नास्ति, अर्थात् धर्मिणः अपि भेदः नास्ति, धर्मयोरपि भेदः नास्ति, तत्र तु विशेष विशेषण भावोपि न भवति। अतएव घटो घटः इति प्रयोगः न जायते। यत्र प्रकारतावच्छेदकेपि क्वचित् भेदः कल्प्यते तत्र तु भवितुमर्हति, यथा घटो नीलघटः अथवा घटः कलशः इत्यत्र नैयायिकानां नये शाब्दबोधः न भवति, भवति लक्षणया सक्तया न भवति। तन्मते तु घटः कलशः इत्यत्र घटपदवाच्या भिन्नः कलशपदवाच्यः। घटपदस्य लक्षणा घटपदवाच्ये, कलशपदस्य कलशपदवाच्ये घटे लक्षणा, तदा बोधः तैः क्रियते। मन्मते तथा नास्ति। घटो घटः इत्यत्र धर्मिणोर्भेदः नास्ति, प्रकारता विशेष्यतावच्छेदकयोर्भेदः नास्ति, वाचक शब्दयोरपि भेदः नास्ति, अतएव तत्र विशेष विशेषण भावः न। किंतु नीलो घटः इत्यत्र धर्मयोर्भेदः, वाचक शब्दयोर्भेदः, घटः कलशः इत्यत्रापि अभेदान्वयः मन्मते। कुतः? अत्र धर्मी स एव, प्रकारतावच्छेदक विशेष्यतावच्छेदकयोर्भेदः नास्ति, किंतु वाचक शब्दयोर्भेदः अस्ति। शब्दोपि शाब्दबोधे विषयः भवति इति कृत्वा अत्रापि वाचक शब्दगतं भेदमादाय अभेदान्वयः अस्माभिः अङ्गीक्रियते। एवञ्च घटः कलशः इत्यत्र बोधः भवति, तत्र घटपदवाच्या भिन्नः कलशपदवाच्यः, अतः अत्र अस्माभिः बोधः अङ्गीक्रियते। घटो घटः इत्यत्र दोषवारणाय नैयायिकैस्तावत् महती कल्पना क्रियते, तादृश्याः कल्पनायाः आवश्यकता नास्ति इति नागोजिभट्टः तत्र भणति। अयं प्रयोगः कथं न भवति इति कारणमपि दत्तम्। अतः अस्तु प्रायेण भवद्भिः अवगतं स्यात्। तदेव वक्ति यत्र यद्यपि अभेदो न संसर्गः राहोः शिरः इत्यादौ औपाधिक भेदेन षष्ठी उपपादनस्य भाष्ये कृतत्वात्, तथापि इतर संबंधानवच्छिन्न विशेषण विशेष्य भाव संसर्गस्य तेन शब्देन अभिधानान् न दोषः इति बोध्यम्।
व्युत्पत्तेः व्युत्पत्तेरिति इदानीम् उक्तं व्युत्पत्तिः अस्ति। का व्युत्पत्तिः? नामार्थयोर अभेद संसर्ग एव इयं व्युत्पत्तिः वर्तते। कुत्र व्युत्पत्तिर्नाम लोकानुभवः निश्चयः। कुत्र निश्चयः वर्तते? नीलम उत्पलम इत्यादौ सर्वत्र प्रातिपदिकार्थयोः परस्परम अभेदान्वयः अनुभव सिद्धः। अतः यदि अत्र प्रातिपदिकार्थे प्रथमा क्रियते तदा अभेदान्वयः स्यात्। तदेव उक्तं व्युत्पत्तिः नीलम उत्पलम इत्यादौ तथा क्लिप्तत्वात् सिद्धत्वात् निश्चितत्वात् इत्यर्थः। अषष्ठ्यर्थ बहुव्रीह्यौ इति अत्र षष्ठी पदं सप्तम्याः उपलक्षणं पूर्वमुक्तमेव मया। अत्र अषष्ठ्यर्थ बहुव्रीहौ इत्यत्र षष्ठी पदं सप्तम्याः अपि उपलक्षणम्। अर्थात् यथा षष्ठ्यर्थ बहुव्रीहौ व्युत्पत्तेः व्यभिचारः नास्ति तथैव सप्तम्यर्थ बहुव्रीहौ अपि व्युत्पत्तेः व्यभिचारः नास्ति। यथा वीराः पुरुषाः यस्मिन् इत्यत्र अव्यभिचारात् एवञ्च प्राप्तोदकादौ इत्यर्थः।